श्रीमन्नारायण दशकम् नैण्टि फोर् शुद्धा निष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपम् परुन्ते शुद्धम् देहेन्द्रियादिव्यपगतमखिलम् व्याप्तमावेदयन्ते नानात्वस्थौल्यकार्श्यादितुगुणजवपुस्सङ्गतो ध्यासितम् ते शिवमहदणुता दीप्तता आचार्याख्याधरस्थारणि समनुमिलक्षिष्य रूपोत्तरारण्या वेदोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्मालीवासना तत्कृतनुभुवन भ्रान्तिकान्तारपूरे दाह्याभावेन विद्या शिखिनि च विरते त्वन्मयि खल्ववस्था एवम् त्वत्प्राप्तितोऽन्यो न हि खलु निखिलक्लेश हानेरुपायो नैकान्तात्यन्तिकास्ते कृषिवदगदषाढुण्यषट्कर्मयोगाः दुर्वैकल्यैरकल्या अपि निगमुपथास्तत्फलानि यप्यवाप्ताः मत्ताः स्वाम् विस्मरन्तः प्रसदति पतनेयाङ्क्य नीतान् विषादान् त्वल्लोकादन्यलोकः क्वनुभयरहितो यत्परार्थद्वयान्ते त्वद्भीतः सत्यलोके पिनसुखवसतिः पद्मभूः पद्मनाभ एवम्भावे त्वधर्माद्वितबहुतमसाम् का कथा नारकाणाम् तन्मे त्वम् छिन्धिबन्धम् वरदकृपणबन्धो कृपापूरसिन्धो याथाथ्या त्वम् मनस्यैव वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्याम् तव तु विरचितौ स्वप्नबोधोपमौतौ बद्धे जीवद्विमुक्तिम् गतवति च भिदा तावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान्ना परो निर्यथात्मा जीवन्मुक्तत्वमेवम् विधमिति वचसा किम् फलम् दूरदूरे तन्नाम शुद्धबुद्धेर्न च लघुमनसोधनम् भक्तितोऽन्यत तन्मे विष्णो कुषिष्ठास्त्वयितु सकलप्रार्पणम् भक्तिभारम् येन स्याम् मङ्षु किञ्चित् गुरोवचनमिलत्वत्र शब्दब्रह्मण्यपीह प्रयतितमनसस्त्वान्न जानन्ति केचित् कष्टम् वन्ध्यश्रमास्ते चिरतरमिह गाम् बिभ्रते निष्प्रसूतिम् यस्याम् विश्वाभिरामाः सकलमलहरा दिव्यनीलावताराः सच्चित्सान्द्रम् च रूपम् निगदितम् तान्न वाचम् यो यावान्यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवम् चानन्यभावस्तदनुभजनमेवाद्रिये शैत्यवैरिन् त्वल्लिङ्गानाम् तदङ्घ्रि प्रियजनसदसाम् दर्शनस्पर्शनादिः भूयान्मे त्वत्र पूजा नतिनुतिगुणकर्माणुकीर्त्यादरोऽपि यद्यल्लभ्येत तत्तत्तवसमुपवृतम् देवदासोऽस्मितेऽहम् त्वद्गेहोन्मार्जनाद्यम् भवतु मम मोहः कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मादिषुलसितचतुर्बाहुमाराधये त्वाम् त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दताम् भक्तियोगः ऐक्यम् ते दानहोमव्रतनियमतपःसाङ्ख्ययोगे दुरापम् त्वत्सङ्गेनैव गोप्यः किल सु कृ प्रतितमाः प्रापुरानुन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वपिबु मनुषे भक्तिमेव त्वमासाम् तन्मे त्वद्भक्तिमेव द्रढय कृष्णवातालयेश श्रीहरये नमः